च for me अथ समाधिपादः अथ योगानुशासनम् योगश्चित्तवृत्तिनिरोधः तदा द्रष्टस्वरूपेऽवस्थानम् वृत्तिसरु अप्यमितरत्रा वृत्तयः पञ्चतैः क्लिष्टा क्लिष्टाः प्रमाणविपर्ययविकल्पनिद्रा स्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम् शब्दज्ञानानुपाति वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बना तमोवृत्तिर्निद्रा अनुभूतविषया संप्रमोषः स्मृतिः अभ्यसवैराग्याभ्यन्तन्निरोधाः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्यसत्कारादरासेवितो दृढभूमिः दृष्टानुश्रविकविषयवितृष्णस्य वैराग्यं तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यम् वितर्कविचारानन्दस्मितारूपानुगमात् सम्प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वस्संस्कारशेषोऽन्यः भवप्रत्ययो विदेहप्रकृतिलयानाम् श्रद्धा वीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषां तीव्रसंवेगानामासन्नः मृदुमध्याधिमात्रत्वात् ततोऽपि विशेषः ईश्वरप्रणिधानाद्वा क्लेशकर्मविपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयं सर्वज्ञबीजम् स एष पूर्वेषामपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनम् ततः प्रत्यक्षेतनाधिगमोऽप्यन्तराया भावश्च व्याधिस्त्यानसंशयप्रमादालस्याविरतिभ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः दुःखदौर्मनस्याङ्गमेजयत्वश्वासप्रश्वासा विक्षेपसह भुवः तत्प्रतिषेधार्थमेकतत्वाभ्यासः मैत्रीकरुणामुदितोपेक्षाणाम् सुखदुःखपुण्या पुण्यविषयाणां भावनातश्चित्तप्रसादनम् प्रच्छर्दनविधारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धिनी विशोका वा वीतरागविषयं वा चित्तम् स्वप्ननिद्रा ज्ञानालम्बनं वा यथाभिमतध्यनद्वा परमानुपरममहत्वास्य वशीकारः क्षीणवृत्तेरभिजातस्येव मणेर्ग्रहीतृग्रहणग्राह्येषु तत्स्थ तदञ्जनता समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः सङ्कीर्णा सवितर्का समापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्रनिर्भासा निर्वितर्का एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वञ्चालिङ्गपर्यवसानम् ता एव सबीजसमाधिः निर्विचारवैशारद्येऽध्यात्मप्रसादः ऋतंभरास्तत्र प्रज्ञा श्रुतानुमानप्रज्ञाभ्यामन्यविषया विशेषार्थत्वात् असतो मा सद्गमय तमसो मा ज्योतिर्गमया मृत्योर्मा गमय ॐ सहनावतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावदीतमस्तु मा विद्विषावहै ॐ त्रयम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् त्योर्मृक्षीयमामृतात् सर्वे जना सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ॐ शान्तिः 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 स्वस्तिकासने अकार उकार मकार बीजाक्षर अर्धमातृकाप्रणवम् दीर्घ स्वास प्राणयामि कपपित्तवा तत्रिदोषनिवारे वज्रासने सूर्यचन्द्र डी शोधन कपालाभाती शीतली शीत्कारि भ्रमरी कण्ठि दोष कनिष्ठ मध्यमा ज्येष्ठ विभाग नुल स्वास प्रश्वास गतिनिष्वेदक प्राणायामेन युक्तेन सर्वरोगक्षये भव सिद्धासनेवोङ्कारणादम् तपस्वाध्याये ईश्वरप्रणिदानानि क्रिया क्रियायोग मन एव मनुष्याणाम् कारणभन्द आरोग्यम् भास्करात् ॐ मित्राय प्रणाम रवये ऊर्ध्वहस्ता सूर्याय पादहस्ता वानवेय अश्वसञ्चाल कघाय दण्डास पूष्टेय अष्टाङ्ग हिरण्यगर्पाय भुजङ्ग मरीचेय पर्वत आदित्याय अश्वसञ्चाला सवित्रेय पादहस्ता अर्काय ऊर्ध्वहस्ता हस्ता भाष्कराय प्रणामासनम् जानन्तर व्यान उधान समान प्राण अपान वायुवे नाग कूर्म क्रुकुर देव तत्तदनुञ्जय उपवायुवे जलसूत्र वस्त्र दौती क्रियये सरिगमपदनी सप्त स्वरये मूलाधार स्वादिष्ट मणिपुर अनाहत विशुद्ध आज्ञा सहस्रा सप्तचक्राये अग्निवायु आकाश पृथ्वी जल पञ्चमहाभूतये शिवलिङ्ग जल पृथ्वी सूर्य अपान वायु आकाश शून्य प्राण ज्ञान राजयोगमुद्रये हठ योगाभ्यासनये वृक्ष गरुड पार्श्व ताड अर्दकटी नटराज वीरभद्र त्रिपूर्णा भूशीर्ष पद्मा मध्य योगमुद्रा वक्र अर्ध मध्येन्द्र गोमुख वुष्ट्र सङ्क वज्र शुक् वज्र कपूत नौका सेतु बन्ता డోలక యోగ నిద్ర సర్వాంగ హల పచ్చ పూరోత్న భుజంగ మకర సర్ప శల ధనుర చక్ర బద్ధ పద్మ కుక్కుట పద్మ సింహ జాను సిర మరీచ చరద్వాజ అర్ధ గోముఖ గర్భ బోణ అకర్ణ ధనురాక పాద శీర్ష అర్ధ కపోతా త్రిముఖా ఏక పాద్రాంచంకా పాశ్వ వజ్రా వజ్ర పాదాంగుష్ట్ర భుజ పీడా కూర్మార్జా మయూర నిరాలంబర అష్టాంగ ఉపవిస్త అనంత శుభ కటి విపరీత కరణీ పద్మ సర్వాంగ ఊర్ధ్వ పద్మ ద్విచక్ర హల వర్తుల శుభ కోర్ణ పీడా మర్కట జఠర పరివృత మల ఉత్కట పాదాంగుస్త్ర పాోత్నా చక్ర హస్త చతురంగ దండ దండేలు సింహాసునక సునక శాంతి శవాసనం సర్వ రోగ నివారిని మన యోగ సాధన యోగాచార్యులు శ్రీ కందగట్టల రెడ్డయ్య గారి యోగాభ్యాసనాల గీతం